नमो नमः। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि भवतां समेषां हार्दं स्वागतं। गतदिने ओडिसायां कमन् पीजी एंट्रेंस एग्जाम आसीत्। तत्र संस्कृतविषये यत् प्रश्नपत्रम् आसीत् तस्य प्रश्नपत्रस्य उत्तराणि कानि कानि भवन्ति, प्रत्येकं प्रश्नस्य किम् उत्तरं शुद्धं वर्तते तद् अधुना वयं पर्यालोचयामः। तर्हि ये केपि परीक्षां लिखितवन्तः ते ससावधानं पश्यन्तु। मित्राणि, इमे प्रश्नाः कान्ट्राक्ट् टीचर् निमित्तं TGT परीक्षायाः कृते SSB मध्येपि आगन्तुम् अर्हति। अतः भवताम् अवधानम् अत्रापि भवतु। चलतु आरभामहे। तर्हि प्रथमः प्रश्नः अस्ति, बृहद्देवतायाः कः रचयिता? तर्हि अत्र यास्कः, पाणिनिः, सौनकः, कात्यायनः इति विकल्पचतुष्टयमस्ति। प्रमुखम् उत्तरं भवति, नाम शुद्धम् उत्तरं शौनकः। बृहद्देवता यदागच्छति झटिति सौनकः एव स्मरणीयः अस्ति। यास्कः तु निरुक्तं रचितवान्, पाणिनिः अष्टाध्यायी रचयिता, पुनः कात्यायनः अस्ति वार्तिककारः। अतः सौनकः बृहद्देवतायाः रचयिता अस्ति। एतस्य उत्तरं भवति सौनक। तदनन्तरं प्रश्नः अस्ति, ऋग्वेदे कः द्वितीयः बृहत्तमः देवता? द्वितीयः बृहत्तमः देवता कः? इदानीं पश्यतु, ऋग्वेदे कः द्वितीयः बृहत्तमः देवता? सूक्तदृष्ट्या, नाम कस्य कतिषु सूक्तेषु स्तुतिः अस्ति। तर्हि रुद्रः, इन्द्रः, अग्निः, सवितृः। तर्हि अत्र उत्तरं भवति द्वितीयः बृहत्तमः कः इति। नाम सर्वोत्तमः बृहत्तमः अस्ति इन्द्रः, 250 सूक्तेषु वर्णना अस्ति, परन्तु अग्निः द्वितीयः बृहत्तमः देवः अस्ति। तर्हि एतस्य उत्तरं भवति अग्नि। तृतीयः प्रश्नः आगच्छति, यजुर्वेदस्य शाखा वाष्कलः, जैमिनियः, पिप्पलादः, काण्वः। तर्हि एतस्य उत्तरं भवति काण्वः। वाष्कलः तु साकल, वास्कल, आश्वालयन, साङ्ख्यायन, माण्डुकायन इति ऋग्वेदस्य, जैमिनीय, राणायनीय, कौथुमीय इति सामवेदस्य, पिप्पलाद, सौनक, मौद, स्तौद, जलद, जाजल, चारणवैद्य इत्यादयः अथर्ववेदस्य शाखाः, माध्यन्दिन, काण्व इति शुक्लयजुर्वेदस्य शाखाः। शाखाद्वयं वर्तते। तर्हि काण्वशाखा यजुर्वेदस्य शाखा वर्तते। एतस्य उत्तरं काण्वो भवति। वेदस्य पादौ किं? पादद्वयं किम् अस्ति? छन्दः पादौ तु वेदस्य, हस्तौ कल्पोत पठ्यते, ज्योतिषामयनं चक्षु निरुक्तं श्रोत्रमुच्यते, शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं, तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते इति वेदस्य पादौ छन्दः वर्तते। शिक्षाघ्राणं, निरुक्तं, श्रोत्रं, ज्योतिषं, चक्षुः, छन्दः तु पादौ वर्तते। कः देवानां दूतः? तर्हि अत्र देवानां दूतः अग्निः भवति। उत्तरम्, एतस्य उत्तरं भवति अग्निः। किमर्थम् इत्युक्ते, यदा हविः दीयते तस्मिन् समये एषः अग्निः एव दूतत्वेन देवेभ्यः हुतवः भवति, नाम हुतं स्वीकृत्य गच्छति। तर्हि दूतत्वेन अग्निः भवति। तर्हि अत्र देवानां दूतः अग्निः वर्तते। यदि भवन्तः नाम अशुद्धम् इति चिन्तयन्ति, कमेण्ट् बाक्स् मध्ये लिखन्तु। यदि कस्मिंश्चित् पुस्तके तथा प्राप्यते अन्यत् किमपि उत्तरं शुद्धं, तर्हि भवन्तः कमेण्ट् बाक्स् मध्ये लिखन्तु। अहं पुनः परिशील्य सूचयामि। डिस्क्रिप्षन् मध्ये यदि अशुद्धं भवति अहं पुनः सूचयामि, चिन्ता मास्तु। गोपथब्राह्मणं केन वेदेन सङ्गच्छते? गोपथब्राह्मणं ब्राह्मणग्रन्थः ऋक्, साम, यजुः, अथर्व। तर्हि एतस्य उत्तरं भवति अथर्व। अथर्ववेदस्य ब्राह्मणग्रन्थः एकः एव अस्ति, गोपथब्राह्मणः वर्तते। वेदे कः दस्योर्हन्ता? दस्युहन्ता कः अस्ति? दस्योः हन्ता नाम दस्युं कः हतवान्? इन्द्रः वर्तते। दस्योर्हन्ता इन्द्रः वर्तते। अष्टमः प्रश्नः अस्ति, सङ्गीतशास्त्रं कस्मात् वेदात् जायते? तर्हि तत्र वेदचतुष्टये चतुर्षु अपि वेदेषु सङ्गीतशास्त्रं, तत् षड् विकाराः सन्ति, सामविकाराः, सामगान पञ्चविधम् अस्ति। तर्हि सङ्गीतशास्त्रं सामवेदे सम्बद्धमस्ति, सामवेदात् जायते सङ्गीतशास्त्रम्। एतस्य उत्तरं साम इति शुद्धं भवति। तदनु प्रश्नः अस्ति, ईशोपनिषद् ड्यास् वेदस्य भवति? ऋक्, साम, यजुः, अथर्व। ईशोपनिषद्, ईशावास्योपनिषद् इति कुत्रचित् लिख्यते, यजुर्वेदस्य अस्ति ईशोपनिषद्।
वस्तुतः ऋग्वेदस्य तु उपनिषद न वर्तते, साङ्ख्यायन कौशितकी ऐतरेय उपनिषद वर्तते ऋग्वेदस्य, सामवेदस्य छान्दोग्य उपनिषद अस्ति, तत्र उपनिषद्ग्रन्थः, अथर्ववेदस्य अपि तत्र प्रश्नोपनिषद वर्तते प्रायः, मुण्डकोपनिषद माण्डूक्योपनिषद इत्यादयः, परन्तु ईशोपनिषद यत् अस्ति यजुर्वेदस्य अस्ति। तदनन्तरम् अधोलिखितेषु अन्तरिक्षस्थानीयदेवता रुद्रः इन्द्रः इति अन्तरिक्षस्थानीयदेवता वर्तते, तर्हि अत्र इन्द्रः इति उत्तरं सम्यक् भवति, अग्निः न वाक् विष्णुः न भवति, इन्द्रः एव सम्यक् उत्तरं वर्तते। मेघदूतस्य अपरभागस्य नाम किं? मेघदूत द्विधा विभज्यते, पूर्व उत्तरभेदेन, तर्हि पूर्वमेघः पूर्व, अपर नाम द्वितीयः यः भागः अस्ति, तर्हि अपरभागः उत्तरमेघः इति कथ्यते, एतस्य उत्तरं भवति उत्तरमेघ। कस्याः वातः प्रियतमः इव प्रार्थनाचाटुकारः भवति, प्रार्थनाचाटुकः प्रियतमः इव शिप्रानद्याः वातः भवति, शिप्रानद्याः वातः प्रार्थनाचाटुकारः भवति। रतिक्रीडायाः परं यथा प्रियतमः प्रार्थयति तथैव शिप्रावातः, शिप्रायाः यः वायुः वर्तते नद्याः समीपे सः वातः अपि तथैव प्रार्थनाचाटुकारः। मेघदूते प्रार्थनाचाटुकारः इति पदं साक्षात् कालिदासेन उक्तं। माघकाव्ये कति सर्गाः विद्यन्ते? माघस्य काव्यं किमस्ति? शिशुपालबद्धमहाकाव्यं, तत्र शिशुपालबद्धमहाकाव्ये 20 सर्गाः सन्ति। एतत् किञ्चित् भवन्तः पश्यन्तु, न वदसतु अहं चिन्तयामि रघुवंशे वर्तते, रघुवंशमहाकाव्ये 18 सर्गाः किरातार्जुनीये सन्ति, 22 सर्गाः प्रायः नैषधीयचरिते वर्तते, श्रीहर्षस्य नैषधीयचरितम् एतद् वर्तते। कुमारसम्भवे तु 17 सर्गाः सन्ति, परन्तु माघकाव्यं यत् अस्ति शिशुपालबद्धं तत्र 20 सर्गाः सन्ति। प्रकृतं प्रतिषिध्य अन्यस्यास्थापनम् अपह्नुतिः भवति, प्रकृतस्य अर्थस्य प्रतिषेधनं कृत्वा अन्यस्य यदि आस्थापनं क्रियते तर्हि तत्र अपह्नुतिः भवति। प्रकृतं प्रतिषिध्य कुत्र अन्यस्य यदि स्थापनं क्रियते तर्हि तत्र अलङ्कारः भवति अपह्नुति, तर्हि एतस्य उत्तरं भवति अपह्नुति, एतत् शुद्धं भवति। उत्प्रेक्ष्य भवेत् सम्भावनोत्प्रेक्ष्य प्रकृतस्य परात्मना इति लक्षणम्। उपमा इत्यत्र साम्यं वाच्यम् अवैधर्म्यं वाक्यैकी उपमाद्वयोः इति लक्षणं। श्लेष इत्यत्र श्लिष्टैः पदैः अनेकार्थाभिधाने श्लेषयिष्यते। ड्यासगणः सर्वलघुपरकः, तर्हि अहं सर्वदा वदामि मनभजस यरत इति स्मरन्तु। तर्हि अत्र मगणः यः अस्ति सर्वगुरु, नगणः सर्वलघु, तर्हि सर्वलघुपरकः गणः भवति न गणः। ज्ञेयं ड्यासतभजा जगौगः, वस्तुतः एतस्य लक्षणम् उक्ता वसन्ततिलका तभजा जगौगः, ज्ञेयं वसन्ततिलकं तभजा जगौगः एवमपि अस्ति, तर्हि एतस्य उत्तरं भवति वसन्ततिलकम् इति उत्तरं सम्यक् वर्तते। लक्षणायाः सर्वाधिकं कति भेदाः निरूपिताः सन्ति? 80 भेदाः वर्तन्ते लक्षणायाः। लक्षणा तेन षड्विधा इति काव्यप्रकाशकारः वदति, परन्तु अनन्तरं लक्षणायाः भेदः 80 साहित्यग्रन्थेषु लक्षणग्रन्थेषु वर्तते। ध्वन्यालोकस्य कः रचयिता अस्ति? ध्वन्यालोकस्य रचयिता आनन्दवर्धनः ध्वनिकारः अस्ति, ध्वन्यालोकः तस्य कृतिः अस्ति। ध्वनिः आत्मा काव्यस्य, काव्यस्य आत्मा ध्वनिः इति तस्य मतं वर्तते। विश्वनाथः तु साहित्यदर्पणस्य रचयिता, मम्मटः काव्यप्रकाशस्य रचयिता, जगन्नाथः पण्डितराजजगन्नाथः रसगङ्गाधरस्य प्रवर्तकः अस्ति, नाम रचयिता वर्तते। परन्तु ध्वन्यालोकस्य रचयिता अस्ति आनन्दवर्धनः। राजहंसः कस्य देशस्य राजा आसीत्? दशकुमारचरितं यत् दण्डिना विरचितं तस्य ग्रन्थस्य प्रश्नः अयं। मालव, अवन्ती, मगध, मिथिला, राजहंसः यः अस्ति सः मगधदेशस्य राजा वर्तते, मगध, तर्हि मगध इति उत्तरं सम्यक् भवति। मानसारः भगवतः शङ्करस्य प्रसादात् किम् आयुधं प्राप्तवान्? मानसारः दशकुमारचरितस्य प्रतिनायकः अस्ति, विलियन्। तर्हि प्रतिनायकः मानसारः भगवतः शङ्करस्य पूजां कृतवान्, प्रसादात् सः गदा रूपकम् आयुधं प्राप्तवान्, तर्हि एतस्य उत्तरं भवति गदा। ड्यासऋते सुखं नास्ति, अन्यारादितरर्थे दिक्शब्दाञ्चुतरपदाजाहि युक्ते इति सूत्रेण तत्र ऋते योगे पञ्चमी भवति, तर्हि कृष्णात् ऋते सुखं नास्ति इति भवति। विना योगे तु कृष्णं विना भवितुमर्हति,
पुनः एतत्तु न, तर्हि कृष्णात् ऋते एतस्य उत्तरं भवति कृष्णात् पञ्चमी सी आन्सर् ठीक भवति, नाम एतत् शुद्धं भवति, क्षम्यताम्। अनन्तरं 22 प्रश्नः आगच्छति, ड्यास् दृष्टो हरिः। तर्हि ड्यास् दृष्टो हरिः इति साक्षात् कौमुद्याः उदाहरणमस्ति, पुण्येन दृष्टो हरिः। तर्हि तृतीया भवति पुण्येन दृष्टो हरिः हेतौ इति सूत्रेण तत्र उदाहरणं दीयते। पुण्येन दृष्टे पुण्यहेतुकः हरिदर्शनम् इत्यर्थः। तदनन्तरं वकारस्य उच्चारणस्थानं किं? वकारस्य उ पुनः अ उभयोः। तर्हि अत्र वकारस्य उच्चारणस्थानं किं वर्तते? कण्ठः तु न, अकुह विसर्जनीयानां कण्ठ, तालु इचसानां तालु, कण्ठोष्ठं न वर्तते। तर्हि अत्र दन्तोष्ठम् अस्ति, वकारस्य दन्तोष्ठम् इति उत्तरं सम्यक् भवति। एतत् उत्तरं सम्यक्, दन्तोष्ठम् इति सम्यक् अस्ति, एतत् अशुद्धं भवति। तदनन्तरं प्रश्नः, कः वृत्तिकारः? अहं यदा कक्षायां पाठयामि सर्वदा व्याकरणकक्षायाः आरम्भे वदामि वाक्यकारं वररुचिं, भाष्यकारं पतञ्जलिं, पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। तर्हि तत्र वृत्तिकारः कः इति आगच्छति। पाणिनिः सूत्रकारं, कात्यायनः वार्तिककारः, पतञ्जलि भाष्यकारः, परन्तु भट्टोजिदीक्षितः वृत्तिकारः अस्ति। सूत्रस्य अधः वृत्तिः वर्तते खलु, कारके इति अधिकृत्य कर्तुरीप्सिततमं कर्म, तदनन्तरं कर्तुः क्रियया आप्तुमिष्टतमं कारकं कर्मसंज्ञं स्यात् इति वृत्तिं कः लिखितवान्? भट्टोजिदीक्षितः वृत्तिकारः अस्ति। तर्हि एतस्य उत्तरं भवति भट्टोजिदीक्षितः। नदीम् अन्ववशिता सेना इति सूत्रेण, व्याससूत्रेण भवति। अत्र तृतीयार्थे इति सूत्रेण नदीम् अन्ववशिता नाम नदी संयुक्ता इति सेना, नदी नद्या सह सम्बद्धा इत्यर्थः। तृतीयार्थे इति सूत्रेण भवति। तदनन्तरम् आभ्यन्तरप्रयत्नः ड्यास् विभज्यते। तर्हि तत्र प्रयत्नः द्विधा, आभ्यन्तरबाह्यश्च पुनः आद्यश्चतुर्धा इति चतुर्धा विभज्यते। वस्तुतः लघुसिद्धान्तकौमुद्यां पञ्चधा इति अस्ति, स्पृष्ट ईषत् स्पृष्ट ईषद् विवृत विवृत संवृतभेदात्, परन्तु अस्माकम् एतत् प्रश्नपत्रं सिद्धान्तकौमुदी आधारेण अस्ति, यतोहि भट्टोजिदीक्षितः प्रश्नः आगच्छति, पुनः अत्र तृतीयार्थे इति कारकप्रकरणस्य आगच्छति, अतः आद्यश्चतुर्धा इति एतस्य उत्तरं चतुर्धा भवति। एतत् सम्यक् उत्तरं वर्तते। एतेषु कः गुणवर्णः अस्ति? गुणवर्णः कः? तर्हि गुण नाम अदेङ्गुणः इति उच्यते। अत् पुनः एङ् गुणसंज्ञकः। अत् नाम ह्रस्व अकारः गुणसंज्ञकः भवति, ह्रस्व अ तु नास्ति। एङ् प्रत्याहारे ए पुनः ओ आगच्छति, तर्हि ए भवति ओ भवति गुणसंज्ञकः, तर्हि एतत् उत्तरं भवति ओ। ओ इति सम्यक् उत्तरं वर्तते, एतत् गुणसंज्ञकः अस्ति। प्रश्नपत्रमस्ति चेत् तद् भवन्तः पश्यन्तु। तदनन्तरं प्रश्नः आगच्छति 28, कः धातोः लिटि, कः धातोः लिटि प्रथमपुरुष एकवचने रूपं भवति? तर्हि एतस्य क धातु न भवति, कृ, अत्र कृ धातु, करोति कुरुतः कुर्वन्ति, तस्य लिटि, लिटि नाम लिटि लकारे प्रथमपुरुष एकवचने किं रूपं? तर्हि चकार इति रूपं साधु भवति। चकार चक्रतुः चक्रुः इति रूपं चलति। चक्रुः बहुवचने भवति, कुर्यात् विधिलिङ्ग्लकारे भवति, कुरु लोट् लकारे भवति, परन्तु अत्र प्रश्नः कः? लिटि प्रथमपुरुष एकवचने चकार, एतत् उत्तरं सम्यक्। मातृशब्दस्य द्वितीया बहुवचने रूपं भवति। मातृशब्द स्त्रीलिङ्ग अस्ति ऋकारान्त, तर्हि मातृन् न भवति, मातरि सप्तमी, मातारम् अशुद्धम् अस्ति, मातृः वस्तुतः अत्र तकारे रु डबल् भवति, नाम रु इति भवति, मातृः इति भवति, तर्हि एतस्य उत्तरं भवति ए, मातृः। तदनन्तरं पो प्लस् अनः एचो अयवायावः इति सूत्रेण ओकारस्थाने अवादेशः भवति, तदनन्तरं पवनः इति एतत् उत्तरं शुद्धं भवति। पीताम्बरः, पीतम् अम्बरं यस्य सः, अथवा पीतानि अम्बराणि यस्य सः, पीताम्बरः यस्य येषां बहुब्रीहि, अन्यपदप्रधान बहुब्रीहि, तर्हि पीताम्बरः इति बहुब्रीहि समासः वर्तते। तत्पुरुषः न, कर्मधारयः दिगु अपि न भवति, उत्तरं तु बहुब्रीहि वर्तते।
अभिज्ञानशाकुन्तलस्य नान्दिः भवति। पश्यतु, नान्दी नाम मङ्गलाचरणमपि कथ्यते, त्रिविधं भवति, नमस्कारात्मकम्, आशीर्वादात्मकं, पुनः वस्तुनिर्देशात्मकं। परन्तु अभिज्ञानशाकुन्तलस्य नान्द्यम् आदौ एव न, तत्र अन्तिमे पदे, श्लोकस्य अन्तिमपदे, या सृष्टिः स्रष्टुराद्या इति श्लोकस्य अन्तिमायां पङ्क्तौ भवन्तः पश्यन्तु, प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीश, तत्र अवतु इति अस्ति। अवतु नाम रक्षतु। तर्हि अत्र आशीर्वादः इष्यते। तर्हि आशीर्वादापरकः भवति अभिज्ञानशाकुन्तलस्य नान्दी। तदनन्तरं तवास्मि गीतरागेण हरिणा प्रशभं हृतः इति केन उक्तम्? अभिज्ञानशाकुन्तलस्य सूत्रधारेण उक्तं। तव गीतरागेण नाम नटी यदा गीतं गायति, ग्रीष्मऋतोः वर्णनं करोति, तस्मिन् समये सूत्रधारः कथयति, तवास्मि गीतरागेण हरिणा प्रशभं हृतः एष राजेव दुष्यन्त सारङ्गेणातिरंहसा इति श्लोकः। तर्हि सूत्रधारः वदति, सूत्रधारेण उक्तम्। एतस्य उत्तरं भवति सूत्रधारः। शाकुन्तले धीवरवृत्तान्तः कस्मिन् अङ्के आयाति? धीवरस्य वृत्तान्तः षष्ठ अङ्के आगच्छति। षष्ठाङ्के, एतस्य उत्तरं षष्ठ अङ्के भवति। शकुन्तला वृत्तान्तमाधारीकृत काव्य प्रणयवल्लरी इत्यस्य कः रचयिता? ओडिया साहित्यस्य प्रश्नः अस्ति। गङ्गाधर मेहर प्रणयवल्लरी इति काव्यस्य रचयिता अस्ति। तर्हि एतस्य उत्तरं गङ्गाधर मेहर भवति। तदनन्तरं मृच्छकट्टिकस्य कः प्रणेता? मृच्छकट्टिकस्य प्रणेता अस्ति शूद्रकः। विशाखदत्तः न, पुनः भवभूतिः अपि न, उत्तररामचरितमस्ति, भासस्य अपि तत्र नाटकानि सन्ति, परन्तु शूद्रकस्य मृच्छकट्टिकं वर्तते। तदनन्तरं निम्नोक्तेषु किं विष्णोः नाम? विष्णोः नाम किमस्ति? सर्वः तु शिवः अस्ति, ईश्वरः अपि शिवः अस्ति, भीमः न भवति, सौरिः इति, सौरिः यः अस्ति, सौरिः सः एव विष्णोः नाम वर्तते। तर्हि सौरिः उत्तरं सम्यक् भवति, एतदेव सम्यक् भवति, एतत् न। तदनन्तरं प्रश्नः आगच्छति, दरिद्रस्य किं विषं भवति? एकः श्लोकः मया पठितः आसीत्, तत्र किमस्ति, अनाभ्यासे विषं विद्या अजीर्णे भोजनं विषं गोष्ठीविषं दरिद्रस्य वृद्धस्य तरुणी विषं। तर्हि गोष्ठी कुत्रचित् सभा इति उच्यते। तर्हि सभा एव विषं भवति दरिद्रस्य कृते, सभा इति उत्तरं सम्यक् भवति। जीवलोकस्य षट् सुखानि मध्ये किं न भवति? तर्हि तत्र अर्थागमः, अर्थकरिविद्या, प्रिया भार्या, एतत् सुखं भवति, परन्तु नित्यरोगिता, नित्यं नाम प्रतिदिनं रोगिता, प्रतिदिनं रोगः भवति चेत् सुखं न। तर्हि एतस्य उत्तरं भवति नित्यरोगिता, बि इति, एतत् सम्यक् भवति। जीवलोके षट् सुखानि मध्ये न भवति नित्यरोगिता। गीतायाः 11 अध्यायस्य नाम किम्? 11 अध्यायः, विभूतियोगः तु न भवति, ज्ञानयोगः अपि न, भक्तियोगः 12 अध्याये, 11 तु विश्वरूपस्य दर्शनं क्रियते अतः अर्जुनेन, अतः विश्वरूपदर्शनयोगः भवति शुद्धम् एतत्। गीतायाः प्रथमश्लोकस्य कः वक्ता? गीतायाः प्रथमश्लोकः, धर्मक्षेत्रे कुरुक्षेत्रे समवेता हि युयोत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय इत्यत्र कः वक्ता अस्ति? वदति कः? धृतराष्ट्र उवाच इति पूर्वं लिखितं। तर्हि धृतराष्ट्रः वक्ता वर्तते। अष्टाध्याय्यां व्यासपादाः विद्यन्ते। पश्यतु, अष्टाध्याय्याम् 8 अध्यायाः सन्ति, प्रत्येकम् अध्याये 4 पादाः सन्ति। तर्हि 8 × 4 32, तर्हि 32 नाम 32 पादाः वर्तन्ते अष्टाध्याय्याम्। व्यासविधं सूत्रलक्षणं संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणं। तर्हि एतस्य उत्तरं भवति षड्। अर्थशास्त्रानुसारं विद्यायाः प्रकारं कतिविधं वर्तते? अर्थशास्त्र, कौटिल्य अर्थशास्त्रे विद्यायाः चतुर्विधत्वं प्रतिपादितम्। अन्वीक्षिकी, त्रयी, वार्ता, दण्डनीति इति 4 विद्याः तत्र प्रोक्ताः। तर्हि अर्थशास्त्रानुसारं विद्यायाः प्रकारं कतिविधं? चतुर्विधम्, एतत् शुद्धम्। रुद्रदाम्नः पितामहस्य नाम किम् आसीत्? रुद्रदाम्न यः अस्ति, तत्र शिलालेखविषये प्रश्नः एषः। तर्हि तत्र रुद्रदाम्नः पितामहस्य नाम, पितामह नाम पितुः पिता, वस्तुतः तस्य पिता जयदाम्न, परन्तु अत्र पितामहविषये प्रश्नः अस्ति। पितामहः कः? चष्टनः। एतस्य उत्तरं भवति चष्टनः। एतत्
रुद्रदाम्नः पितामहस्य नाम चष्टनः वर्तते। सुदर्शनः तु ह्रदस्य नाम, महाक्षत्रपः अपि तस्य उपाधिः, महाक्षत्रपः रुद्रदाम्नः उपाधिः वर्तते। परन्तु पितामहः कः? चष्टनः। प्रयागस्तम्भाभिलेखे का लिपिः प्रयुक्ता? प्रयागे नाम इलाहाबादे, इदानीं प्रयागराज इति कथ्यते, तत्र एकः स्तम्भाभिलेखः अस्ति, तत्र ब्राह्मीलिपिः प्रयुक्ता। ब्राह्मीलिप्या तत्र लेखनं कृतमस्ति। तर्हि तत्र प्रयागस्तम्भाभिलेखे ब्राह्मीलिपि प्रयुक्ता। नमो भरन्त एमसि इत्यत्र एमसि केन सूत्रेण भवति? एमसि आज्यसेः असुख, पुनः आत ऐ, पुनः इदन्तोमसि, इदन्तोमसि इति सूत्रेण अत्र एमसि भवति। एतत् उत्तरं सम्यक्। तदनन्तरं प्रश्नः आगच्छति, निम्नोक्तोदाहरणेषु तुमर्थकप्रत्ययस्य प्रयोगः, तुमर्थकप्रत्ययस्य, अत्र अशुद्धमस्ति, प्रत्ययस्य प्रयोगः कुत्र दृश्यते? एते प्रश्नपत्रं निर्माणं कुर्वन्ति प्रश्नपत्रस्य, परन्तु अशुद्धं भवति, तत्र परिशीलनमपि न कुर्वन्ति। तर्हि अत्र सजनास इन्द्र इत्यत्र न, यतोहि तुमर्थाच्च भाववचनाच्च इति सूत्रेण चतुर्थी विभक्ति भवति। नमो भरन्तयमसि इत्यत्र न, तावां वास्तूनि उष्मसि गमध्यैः, पुनः पितेव सुनवे अग्ने। तर्हि अत्र सुनव इति भाववाचकः शब्दः अस्ति, तर्हि एतस्य उत्तरं भवति पितेव सुनेव अग्ने सुपायनो भव इति उत्तरं शुद्धं भवति। कस्य वेदस्य अन्यत् नाम ब्रह्मवेदः भवति? कस्य वेदस्य अन्यत् नाम? अत्र अथर्ववेदस्य अन्यनाम ब्रह्मवेदः भवति। अथर्ववेदस्य ऋत्विकी अपि ब्रह्मा इति कथ्यते। तर्हि अथर्ववेदस्य अन्यत् नाम ब्रह्मवेदः। बृहति छन्दसः अक्षरसङ्ख्या का? बृहति छन्दसः अक्षर, वस्तुतः अत्र 24 इति गायत्री इत्यस्य अस्ति, 40 इति पङ्क्तिछन्दसः लक्षणमस्ति, 44 इति 44 इति त्रिष्टुप्छन्दसः लक्षणमस्ति। परन्तु अत्र किं लिखितं? बृहति छन्दसः 36, एतत् उत्तरं सम्यक्। तदनन्तरं शिखरिणी छन्दसः प्रत्येकः पादः कति वर्णविशिष्टः? रसैः रुद्रैः छिन्नाः यमनसफलागः शिखरिणी, यमनसफलागः शिखरिणी। तर्हि एवं लिखामः चेत् तत्र 17 अक्षराणि भवन्ति, लक्षणे एव ज्ञायते। तर्हि छन्दसः प्रत्येकपादे 17 वर्णाः भवन्ति। तर्हि सी शुद्धम् उत्तरं भवति। निरीश्वरवादिदर्शनं नास्तिकदर्शनं किमस्ति? निरीश्वरवादी मीमांसादर्शनं वर्तते। बौद्ध जैन मीमांसा इत्यादयः निरीश्वरवादिदर्शनानि भवन्ति। योगः वेदान्त वैशेषिक इत्यादयः ईश्वरवादिदर्शनं भवति। तर्हि निरीश्वरवादी इति कथनेन तर्हि मीमांसायाः ग्रहणं भवति, एतत् शुद्धम् उत्तरं। तदनन्तरं प्रश्नः आगच्छति, यः जीर्णानि वस्तूनि उद्धरते तस्य किं भवति? नाम नूतनं न निर्माय पुरातनं नाम जीर्णानि वस्तूनि अपि उद्धरति चेत् तर्हि तस्य किं भवति? पुण्यम् अष्टगुणं भवति। तस्य पुण्यम् अष्टगुणं भवति। एतस्य उत्तरं पुण्यम् अष्टगुणम् इति शुद्धं भवति। दक्षिणप्रवणा भूमिः नराणां कृते किं भवेत्? वस्तुतः वास्तुशास्त्रस्य विषयः अयं। दक्षिणप्रवणा भूमिः या अस्ति सा तु नराणां कृते मृत्तिदा, मृत्युप्रदायिका भवति। तर्हि मृत्तिदा भवेत्। एतस्य उत्तरं मृत्तिदा इति सम्यक्। डी। भचक्रे कति राशयः भवन्ति? 360 डिग्री भचक्रं। तर्हि तत्र कति राशयः भवन्ति? 12 राशयः भवन्ति। घट्यामपि 12 अङ्काः सन्ति। तर्हि मेषवृषमिथुनकर्कट इत्यादि रूपेण तत्र 12 राशयः सन्ति। एतस्य उत्तरं भवति 12। को ग्रहः सामवेदाधिपः? सामवेदस्य अधिपः कः? वस्तुतः सामवेदस्य अधिपः सूर्यः इति कथ्यते। तर्हि सूर्यस्य परं नाम रविः। तर्हि एतस्य उत्तरं भवति रविः। एतेषु ग्रहेषु रविः एव सामवेदस्य अधिपः अस्ति, सामवेदाधिपः। तर्हि उत्तरं रविः। हिमवान् महाभारतस्य श्लोकः अस्ति। हिमवान् पारियात्रश्च बिन्धो मलय एव च चत्वारः पर्वताः केन पातिता भुवि तेजसा इति महाभारतस्य श्लोकः वर्तते। वस्तुतः यक्षयुधिष्ठिरसंवादे एषः श्लोकः वर्तते। तर्हि तत्र उत्तरं भवति पारियात्रः, हिमवान् पारियात्रः इति। तदनन्तरं प्रश्नः आगच्छति 58। क्षत्रियाणां किं देवत्वं भवति?
युद्धं त्राणं यजं ईश्वस्त्रं तर्हि क्षत्रियाणां देवत्वं भवति ईश्वस्त्रम् एतत् शुद्धं वर्तते। रीतिरात्मा काव्यस्य वामन क्षेमेन्द्रस्य तु औचित्य भवति कुन्तकस्य तत्र वक्रोक्तिः भवति प्रायः। भामहन काव्यालङ्कारस्य प्रायः रचयिता अस्ति। वामनस्य रीतिरात्मा काव्यस्य इति उच्यते। तर्हि रीतिरात्मा काव्यस्य इति वामनस्य उक्तिः वर्तते। वामनः विद्या नाम नरस्य रूपमधिकं प्रच्छन्नं गुप्तं धनं विद्याभोगकरी यशस्सुखकरी विद्या गुरुणां गुरुः विद्याबन्धुजनो विदेशगमने विद्यापरा देवता विद्याराजसु पूज्यते न हि धनं विद्याविहीनः पशुः। तर्हि प्रच्छन्नं गुप्तं धनं भवति। एतस्य उत्तरं भवति गुप्तं। विद्या नाम नरस्य रूपमधिकं प्रच्छन्नं गुप्तं धनम् एतत् ड्यासविधं प्राहुः एतत् चतुर्विधं प्राहुः साक्षात् धर्मस्य लक्षणम् इति श्लोकांशः वर्तते। चतुः इति उत्तरं सम्यक् वर्तते। ब्रह्मचर्यादि विधिः ब्रह्मचर्य इत्यादि विधिः कुत्र कस्मिन् अध्याये अस्ति? तर्हि मनुस्मृतौ द्वितीय अध्याये वर्तते ब्रह्मचर्य इत्यादि विधिः नाम कस्य विधिः कः इति तत्र वर्णना वर्तते द्वितीय अध्याये। तर्हि द्वितीये इति उत्तरं सम्यक् बि। तदनन्तरं प्रश्नः आगच्छति शुकनाशोपदेशः इत्यत्र शुकनाशशब्दस्य कः समासः? पश्यतु शुकनाशोपदेशे शुकनाशशब्दे कः समासः अस्ति? तर्हि शुकस्य नाशेव नाश यस्य सः यस्य येषां बहुब्रीहि। तर्हि शुकनाश इति शब्दस्य समासः वर्तते बहुब्रीहि अन्यपदप्रधान बहुब्रीहि। अत्र शुकस्य नाश शुकश्चासौ नाश शुकश्च नाशश्च इति न भवति। एतस्य उत्तरं भवति बहुब्रीहि। अधोलिखितेषु किं भर्तृहरिणा न लिखितं? शतकत्रयं लिखितं नीतिशतकं शृङ्गारशतकं वैराग्यशतकं परन्तु अत्र किं न लिखितम् इति प्रश्नः। तर्हि भर्तृहरिणा किं न लिखितं? चण्डीशतकं न लिखितम्। एतस्य उत्तरं भवति चण्डीशतकम्। कथासरित्सागरस्य को रचयिता? कथासरित्सागरस्य रचयिता कः? सोमदेवः वर्तते। सोमदेवस्य रचना वर्तते कथासरित्सागर। रावणबद्धं केन विरचितं? वस्तुतः भट्टिना विरचितं। भट्टिः रचयिता अस्ति। तस्य भट्टिकाव्यम् अपि कथ्यते। रावणबद्धं व्याकरणशिक्षणाय रचितमासीत्। तर्हि भट्टिना विरचितं रावणबद्धं काव्यम्। एतस्य उत्तरं भवति भट्टि। कुमारदासः तु जानकीहरणं राजशेखरकाव्यमीमांसा एवं। शिवराजविजयं केन विरचितं? शिवराजविजयं सुबन्धुः सोमदेव त्रिविक्रमभट्ट अम्बिकादत्तव्यास प्रसिद्धम् अस्ति काव्यम्। अम्बिकादत्तव्यासस्य कृतिः। तर्हि अम्बिकादत्तव्यास इति उत्तरं शुद्धं भवति। तदनन्तरं प्रश्नः आगच्छति बाङ्गमनसः आख्यानं कस्मिन् ब्राह्मणे आयाति? ब्राह्मणग्रन्थेषु गोपथ ऐतरेय वंशब्राह्मणे शतपथब्राह्मणे इति मया दृष्टं पुस्तके। तर्हि शतपथब्राह्मणे बाङ्गमनसः आख्यानम् अस्ति। यस्य पुत्रो वशीभूतो भार्या छन्दानुगामिनी विभवे यस्य सन्तुष्टिः तस्य स्वर्गैः वहः इति श्लोकः वर्तते। मध्ये भार्या इति भवति। भार्या इति उत्तरं शुद्धम्। अत्र भार्या इति भवति। तदनन्तरम् उपमा अर्थगौरवं पदलालित्यं च एतेषां समाहारः कस्य काव्ये दृश्यते? वस्तुतः उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः इति उक्तिः अस्ति एव। तर्हि माघस्य काव्ये समाहारः भवति एतेषां त्रयाणाम्। एतस्य उत्तरं भवति माघस्य। एवं प्रकारेण 70 प्रश्नाः अत्र आसन्। अहं चिन्तयामि मम प्रयासः भवतां कृते अवश्यम् उपयोगाय कल्पेत। भवतां सफलतायै संस्कृतछात्राणां कृते एव मम प्रयासः अस्ति। मित्राणि वयं पुनर्मिलामः। धन्यवादाः। जयतु भारतं जयतु संस्कृतम्। एकं निवेदनं यदि भवन्तः चिन्तयन्ति मम प्रयासः अन्येषां परीक्षार्थिनां कृते अन्येषां संस्कृतछात्राणां कृते उपयोगाय कल्पते तर्हि अन्येभ्यः प्रेषयन्तु अन्यान् प्रेरयन्तु। भवतां प्रतिपुष्टिः सदा काम्या। कृपया कमेण्ट् बाक्स् मध्ये अवश्यं भवतां प्रतिपुष्टिं यच्छन्तु। यदि अशुद्धम् अस्ति कुत्रचित् तर्हि भवन्तः सूचयन्तु। अहं पुनः डिस्क्रिप्शन् मध्ये अथवा कमेण्ट् मध्ये लिखामि शुद्धं कृत्वा। अस्तु। जयतु भारतं जयतु संस्कृतम्।